सकलमना पाकर योगम योग्यत्वदाश्रय असंशयं समग्रं श्री दक्षिणो ज्ञानं देहं सविज्ञानमिदं वक्ष्यामि शेषतः यज्ञापानेन भूयोऽन्यज्ञातव्यमवशिष्यते सर्वेषु कश्चिज्ञाति सिद्धये यततामपि सिद्धानां कश्चिन्मां वेत्ति तत्त्वतः भूमिरापो जलो वायुः मनो बुद्धिरेव च अहङ्कार इति यमे भिन्ना प्रकृतिरष्टधा अपयमितस्पन्यां प्रकृतिं मे परां जीवभूता महाबाहो ययेदं नायते जगत् एतद्योगिनि भूतानि सर्वाणि तु परालय अहं कृष्णस्य जगतः प्रभवः प्रलयस्तथा मत्ता परतरं नान्यत् किञ्चिदस्ति धनञ्जय मयि सर्वमिदं प्रोक्तं सूत्रे मणिगणानिव रसोऽहमस्तु कौन्तेय ब्रह्मास्मि शशिसूर्ययो प्रणवः सर्ववेदेषु सप्तके पौरुषप्तिषु पुण्यो गन्धर्वतीव्यां च तेजश्चास्ति विभावसो जीवनं सर्वभूतेषु तपश्चास्ति तपस्विषु बीजमां सर्वभूतानां वेदे पार्थ सनातनम् बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहं बलं बलवतां चाहं कामरागविवर्जितां धर्मविरुद्धभूतेषु कामोऽस्मि परतर्षभः येषैव सात्विका भावा राजसास्त्रमसाश्रये मत्तैवेति काम्येन त्वं तेषु ते मयि निर्गुणमये भावैर्देवि सर्वमिदं जगत् मोहितं नामि जानाति मामेत्य परं भव्यः देवी एषा गुणमयी मम माया दुरत्यया मामेव ये प्रपद्यन्ते मायावी तां तरन्ति ते न मां दुष्कृतिनो मूढा प्रपद्यन्ते नराधमः मायया प्रेरितज्ञानासुरं भावमाश्रिताः चतुर्विधा भजन्ते मां जनाः सुकृतिनोऽर्जुन पार्थो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभः येषां ज्ञानी नित्ययुक्ता ये भगवद्गीर्विशिष्यते प्रियो ज्ञानिनोऽत्यन्तः स च मम प्रियः तारः सर्वे वैते ज्ञानी त्वात्मैवमेव आश्रितः संयुक्तात्मा मामेव दुर्गमं बहुना निर्गणामन्ते ज्ञानानां प्रपद्यते वासुदेवः सर्वमिति स महात्मा सुदुर्लभः ज्ञानः प्रपद्यन्ते देवता तत्तं नियममासाय प्रकृत्या नियता स्वया यो यो याम्यां तनुं तत्त्वा श्रद्धया चितुमिच्छति तस्य तस्याचलां श्रद्धां तामेव विदधाम्यहम् सत्यया श्रद्धया युक्तः तस्याराधनमीयते लभते च तथा कामान् येव गीतागीतान् अन्तवत्तो बलं तेषां तद्वत्तर्वमेधसां देवादेव यो याति मद्भक्ता यान्ति मामपि अव्यक्तं व्यक्तिमापन्नं मन्यन्ते मामबुद्धयः परमपावनतो मामेवोत्तमः नाम प्रकाश सर्वस्य योगमाया समामित मूढोऽयं नाभिजानाति लोको मामजमव्ययम् वेदाहं संहितानि वर्तमानानि चार्जुन भविष्याणि च भूतानि मां तु वेद न कश्चन गङ्गमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप येषां कर्तगतं पापं जनानां पुण्यकर्मणां ते गन्धमोहनिर्मुक्ता भजन्ते मामदृढता रामरणमोक्षाय मामाश्रित्य यतन्ति ते ब्रह्मतत्त्वतो कृष्णां मध्यात्मं कर्म चाखिल सारिभूतानि देवं मां सारियज्ञं चिरे विदुः प्रयाणकाले च मां ते विदुर्युक्तचेतस ॐ तत्सत् श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां